आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः मोर्चाय ब्राह्मये सम्ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् तस्यैवं ब्राह्मणो विद्यात् तस्य देवा असन्नसे लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमं मनिषाण सर्वं मनिषाण शिखायि वषट् आशिशानो वृषभो न युद्धो घनः पाभनश्चर्षणेना सङ्क्रन्दनानिमिषये कवीरशतकिंसेन अजयत्सागमिन्द्रः सङ्क्रन्दनेनानिमिषेण जुष्णुना जित्कारेण दुष्यबलेन धृष्णुना इन्द्रेण जयदत्सहध्वञ्जितो न ऋषिहस्तेन वृष्टः सजलहस्तैस्त्रिरङ्गभिर्वशीन्द्रादयुधयुन्द्रो पगं दृष्टजित्स्वामबाबागशब्दो अर्धधर्मप्रतिगिताभिरस्ता बृहस्पते प्रदीयारथेन जयद्दवज्रप्रणन्दमोजसा इमगं सजाता अनुवीरयद्धमिन्द्रगं सखं प्रबद्धं बलविज्ञायस्थवीरः प्रवीरः सहस्वानुवादिहमानवग्रह अभिवीरो विदत्तागहोजाजैत्रमिन्द्ररथमादिष्ठगोपिते अभिगोत्राणुगदागाहवानो दायो वीरशतमन्युरिन्द्रः वनः प्रदनाडाडयुद्धास्मात् अवदप्रयत्स इन्द्र आदान्नेता बृहस्पतिर्दक्षिणा यज्ञः प्रयेति सोमः देवसेनानामभिवञ्जति जयन्तीनां मरुतायन्तग्रे इन्द्रस्य वृष्णावर्णस्य राज्य आदित्यानां मरुताग्रम् महामनदां भवनच्यवाघोषा देवानां जयदामुदस्थात् अस्माकमिन्द्रः समृद्धे कृष्णयायवस्ताजयन्ता अस्माकं वीरा उत्तरे भवन्तु अवदाहवेड उद्धर्षयमघवन्नायुध यत्सत्त्वनां मामकानां महागंसि उद्धृत्रहन्वाजिनान् वाजिनान् यद्रथानां जयतामेतुघोषः उपप्रेतदेदाननस्थिरावस्सन्तभागवः इन्द्रावशर्म यच्चत्वना धृष्याय साधस अवदृष्टा परापदशरभ्ये ब्रह्मजगंसिदा समेषाङ्गञ्चनाच्चिडः कर्माणि ते वर्मभ्यश्चादयामि सोमस्तराजामृतेनाभिवस्ता पुरार्वरीयावरिवस्ते अस्तु जयन्तन्वनुमदन्तु देवाः यत्र बाणाः सम्वदन्ति कुमाराभिषिकाः इन्द्राणस्तत्र वृत्रः विश्वाः कर्म यच्छत कवचायहम् प्रतिपूर्षमेककपालान् निर्वपत्येकमतिरिक्तं यान्तो गृह्यास्मस्तेभ्यः कमकरं वशोनागम् कर्म यजमानस्य धर्म मे यच्चैक एव रुद्रः तस्थागस्ते रुद्रवधुस्तञ्जुरस्वेषते रुद्रभागसहस्रस्राम्बिकया तञ्जुरस्तभेटजङ्गलेश्वाय पुरुणाय भेटजमथ अस्मभ्यं भेटजं यथा सति सुखं मेधाजभेष्यावामरुद्रमदिमच्युतदेवन्द्र्यं यथानश्लेयसक्करत्यथानो वस्य सक्करत्यथानः पशुमदक्करत्यथानो व्यवदाययाते त्र्यम्बकैयजामहे सुगन्धिं वट्टिवर्धनम् उर्वारुकमिव बन्धनाज्ञात्मक्षेयमामृधात् वेगते रुद्रभागस्तञ्जुरस्वतेनावसेन परो मोजपतोति ह्यवततथन्वापिनागहस्तकृत्तिवासाः प्रतिपूर्णमेककपालान्यर्भवति जाता एव प्रजा रुद्राण्यरपदयते एकमतिरिक्तम् धनुष्यमाणा एव प्रजा रुद्राण्यरपदयते एककपाला भवन्ति एकथैव रुद्रण्यरपदयते माभिघारयति तदभिघारयेत् दरपचारिणकं रुद्रं कुर्यात् एकान्मुखेन यन्ति तद्भिरुद्रस्य भागधेयम् मान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रं निरवदयते रुद्रो वा अपशुकाय आहत्येनातिष्ठत असौ ते पशुरितिर्दिशेद्यं दृश्यात् यमेव द्वेष्टि तमस्मै पशुन्निर्दिशति इति न दृश्यात् आकस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशूनिघ्नस्ति नारण्यान् चतुष्पथे जुहोति एष वा अग्नीनां पद्भीषो नाम अग्निवत्येव जुहोति अध्यमेन पर्णेन जुहोति सृग्भेण अथो खलो दमेनैव होतव्यम्
अन्ततयेव रुद्रन्यरपदयते एषते रुद्रभागः सहस्रस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसा तया वा एषयिनस्ति जगमहिनस्ति तयेवीनगं सहस्मयति भेषजङ्गमयित्याह तावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोति अवाम्बरुद्रमतिमहीत्याह आदिरमेवीतामाजास्ते त्र्यम्बकं यजामयित्याह प्रत्यार्मुष्येयमामृतादिदिवावीततः उत्किरन्ति भगस्य लीप्सन्ते मोदे कृत्वा सजन्ति यथा जनयते वसङ्कदाति आदृगे वदते एतदे रुद्रभागयित्याह निरवत्यै अप्रतीक्षमायन्ति अपपरिरिन्दति रुद्रस्यान्तरिहत्यै प्रवा एते स्मां लोकाच्च वन्दे ये त्र्यम्बकैश्चरन्ति आदित्यं चरं पुनरेत्यनिर्भवति यम्ब अदितिः अस्यामेव प्रतिष्ठन्ति नेत्रत्रयाय बहुषडे पुनग्ने रुद्रो असुरो महादिवस्तकं शद्धो मारुतं प्रक्रियेषुषे संवादेरुणेर्याशङ्गयस्तं बोधापितरप्पादिनुत्पणाः राजानमध्वरस्य रुद्रकं मातारकं सत्तेजकं राधस्याः अग्निं पुरातनयत्नोरचित्ताध्यरञ्जरूपमवधेनुनद्ध त्वमग्ने रुद्रो असुरो महादिवः शद्धो मारुतं प्रक्रियेषुषे संवादेरुणेर्याशङ्गयाः देवादेवेषु श्रयध्वम् प्रथमाद्वितीयेषु श्रयध्वम् द्वितीया तृतीयेषु श्रयध्वम् तृतीयास्तुतीर्थेषु श्रयध्वम् चतुर्थाः पञ्चमेषु श्रयध्वम् पञ्चमा षष्ठेषु श्रयध्वम् षष्ठा सप्तमेषु श्रयध्वम् सप्तमा अष्टमेषु श्रयध्वम् अष्टमा नवमेषु श्रयध्वम् नवमा दशमेषु श्रयध्वम् दशमा एकादशेषु श्रयध्वम् एकादशा द्वादशेषु श्रयध्वम् द्वादशास्त्रयोदशेषु श्रयध्वम् त्रयोदशाश्चतुर्दशेषु श्रयध्वम् चतुर्दशाः पञ्चदशेषु श्रयध्वम् पञ्चदशाः षोडशेषु श्रयध्वम् षोडशाः सप्तदशेषु श्रयध्वम् अष्टादशेषु श्रयध्वम् एकान्नविंशेषु श्रयध्वम् एकान्नविंशेषु विकंसा एकविकंसेषु श्रयध्वम् एकविकंसाद्वाविकंसेषु श्रयध्वम् त्रयोविकंसेषु श्रयध्वम् त्रयोविकंसाश्चतुर्विकंसेषु श्रयध्वम् चतुर्विकंसा पञ्चविकंसेषु श्रयध्वम् पञ्चविकंसाष्टविकंसेषु श्रयध्वम् षट्विकंसा सप्तविकंसेषु श्रयध्वम् सप्तविकंसा अष्टाविकंसेषु श्रयध्वम् अष्टाविकंसा एकान्नत्रिकंसेषु श्रयध्वम् एकान्नत्रिकंसास्त्रिकंसेषु श्रयध्वम् त्रिकंसा एकत्रिकंसेषु श्रयध्वम् एकत्रिकंसा द्वात्रिकंसेषु श्रयध्वम् द्वात्रिकंसास्त्रयस्त्रिकंसेषु श्रयध्वम् देवाः स्त्रिरेकादशास्त्रिस्त्रयस्त्रिकंसाः उत्तरे भवत उत्तरवर्त्मान उत्तरसत्त्वानः कामयिदं जुहामि तन्मे समृध्यताम् अयज्ञस्यामपदयोर्हीना भूर्भवस्वस्वाहा अस्ताय फटे हगुंसस्य जगद्वधुरन्दरिक्कसत् मे दिगदस्य जद्गुरा नसते विषद्वरसदसत्यामसदब्जागोदाद्रिजारितं बृहते प्रातद्विष्टपदे वीर्याय मृगानभीमत्वजनागिरिष्ठाः यस्यारिषत्कृषिविक्रमणेष धिष्ठयन्ति भवनानि विश्वा त्र्यम्बकं सङ्घ्रिमुष्टिवर्धनम् उर्वारुकमिवबन्धनान् मृत्योर्मुक्षीयमामृतात् तत्सवितुर्वृणीमहे वयं देवस्य भोजनम् श्रेष्ठकं सर्वधातमं स्वयंभगस्य धीमहि कृष्णर्योनिं कल्पय तत्तत्कारूपाणि विगोदतु आसञ्जत प्रजापतिर्धाता गद्धं दधातु ते नमः पार्वतीपतये हर हर महादेव सद्गुरुस्वामिनः जय அஷ்டாங்க நமஸ்காரம் சாஷ்டாங்கமாக பண்ணக்கூடிய ஒரு 8 நமஸ்காரம் மகாதேவாதித்யோ நமஹ அப்படின்னு சொல்கிறப்ப நமஸ்காரம் பண்ணணும் யாராருக்கும் முடிகிறதோ தம்பதி சமேதரா ஓம் हिरण्यगर्भस्वमवर्तदाग्रे भूतस्य जातपतिरेक आसीत् तदाधार पृथिवीञ्जामुदे तस्मै देवाय हविषा विधेम वामहेश्वराभ्यां नमः ஓம்
वैगयिद्राजा जगतो बभूव यजेशे अस्य द्युपदश्च दुष्पदस्तस्मै देवाय हविषा विधेम उमामहेश्वराभ्यां नमः सबुद्धिया उपवाहस्य विष्ठा सतश्च योनिमसदश्च विवाह उमामहेश्वराभ्यां नमः ॐ महेद्यो पृथिवी जनयः यज्ञं मिमीक्षता कृतान्नो हरिमभिः उमामहेश्वराभ्यां नमः ॐ पश्वादय पृथिवीमुदद्यां वरत्रादे मनुतां विष्ठितं जगते तदन्दुभे सजोरिन्द्रेण देवैर्दूराद्बीज अपसेधशत्रून् उमामहेश्वराभ्यां नमः ॐ अग्नेयसुपथाराय अस्मान् विश्वानि देव वयुनामि विद्वान् योऽध्यस्मज्जुहुराणवेनो भूयिष्ठान्ते नमवक्तिं विधेम उमामहेश्वराभ्यां नमः ॐ याते अग्ने रुद्रयातनोऽस्तयानः तस्यास्ते स्वाहा उमामहेश्वराभ्यां नमः इमयमप्रस्तरवायुधीदाङ्गिराभिः संविधान त्वामन्द्राः कविशस्त्ववहन्वे राजन हविषामादयस्व उमामहेश्वराभ्यां नमः अथात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्गाजं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्गाङ्गं नागयज्ञोपवीतिनं व्याघ्रजन्मात्करीयं च वरेण्यमभयप्रदं मण्डलवक्षसोत्राभ्यामन्वितं शूलवानिनं ज्वलन्तं पिङ्गलजडाजिखामद्योदधात् वृषस्कन्धसमारूढमुमादेहार्धदारिणम् अमृतेनात्मृतं घृष्टं दिव्यभागसमन्वितं दिग्देवता समायुक्तं सनासरणवस्वतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वे विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् प्रजनने ब्रह्मा तिष्ठतो पादयोर्विष्णुस्तिष्ठतो हस्तयोर्हरस्तिष्ठतो बाह्वारिन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे वचवस्तिष्ठन्तो वक्त्रे सरस्वती तिष्ठत आशिकयार्वाजस्तिष्ठत नयनयोश्चन्द्रादित्यो तिष्ठेत कर्णयोरश्विनो तिष्ठेत लाडे रुद्रास्तिष्ठन्त मूर्ध्यादित्यास्तिष्ठन्त शिरसि महादेवस्तिष्ठत शिखायां वामदेवस्तिष्ठत पृष्ठे पिनाकी तिष्ठत पुरतः शूली तिष्ठत पार्श्वया शिवाजङ्गरो तिष्ठेत सर्वदा वायस्तिष्ठत सर्वदाग्निर्ज्वालामाला परिवृतस्तिष्ठत सर्वेषु सर्वादेवतास्थानं तिष्ठन्त मां रक्षन्त सर्वान् महाराजीयान् रक्षन्त अग्निर्मे वाजिश्रुतः पाद्युदये हृदयं मयि अहममृते मृतं ब्रह्मणि वायुर्मे प्राणे श्रुतः प्राणो हृदये हृदयं मयि अहममृते मृतं ब्रह्मणि सौर्या मे चक्षुषि श्रुतः चक्षुरहृदये हृदयं मयि अहममृते मृतं ब्रह्मणि चन्द्रमा मे मनसि श्रुतः मनो हृदये हृदयं मयि अहममृते मृतं ब्रह्मणि दिशा मे श्रात्रे श्रुताः श्रात्रगं हृदये हृदयं मयि अहममृते मृतं ब्रह्मणि आपो मे रेतसि श्रुताः प्रेतो हृदये हृदयं मयि अमृतं ब्रह्मणि श्री मे शरीरे श्रुता शरीरकं हृदये हृदयं मयि अहममृते मृतं ब्रह्मणि ओषधि वनस्पतयो मे लोमसुश्रुताः लोमानि हृदये हृदयं मयि अहममृते मृतं ब्रह्मणि इन्द्रो मे बले श्रुतः बलकं हृदये हृदयं मयि अहममृते मृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रुतः मूर्धा हृदये हृदयं मयि अहममृते मृतं ब्रह्मणि ईशानो मे मन्यो श्रुतः अन्यहृदये हृदयं मयि अहममृते मृतं ब्रह्मणि आत्मा आत्मनि श्रुतः
आत्मा हृदये हृदयं मयि गममृते मृतं ब्रह्मणे धर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनरागोतमागात् वैश्वानरारश्मिभिर्वावधानः समृतस्य गोपाः गन्धाक्षतपत्रपुष्पधूपदीपनैवेद्यता गोरेरभ्यर्च आत्मान् प्रत्याराधयेत् आराधितो मनुष्ये त्वं सिद्धेर्देवासुरादिभिः आराधयामि भक्त्या त्वां गृहाण महेश्वर नमः पार्वतीपतये हर हर महादेव नमः शिवकाम्यै जगदम्बिके பரமேஸ்வரனை குறித்து தியான ஸ்லோகம் சொல்லுவா. 2 பேரும் சொல்லுவா. பாதிப்பெல்லாம் திருப்பி சொல்லுவா. நீங்களும் அதை திருப்பி. நிராமயம் வஸ்து சர்கஸ்திதிலயாதிகம் నిర్గుణం నిష్కళం నిత్యం మనోవాచామగోచరం గంగాధరం శశిధరం జటామకుటశోభితం శ్వేతభూతిత్రిపుండ్రేణ విరాజితలలాటకం లోచనత్రయ సంపన్నం స్వర్ణకుండలశోభితం స్మేరాననం చతుర్బాహుం ముక్తాహారోపశోభితం అక్షమాలాం సుధాకుంభం చిన్మయే ముద్రికామపి పుస్తకం చ భుజైర్దివ్యైః దధానం పార్వతీపతిం శ్వేతాంబరధరం శ్వేతాంబరధరం రత్నసింహాసనస్థితం సర్వాభీష్టప్రదాతారం మఠమూలనివాసినం వామాంకే సంస్థితాం గౌరీ బాలార్కాయుత సన్నిభా జపకుసుమ సహస్ర సమానశ్రియమీశ్వరీ సువర్ణరత్న ఖచిత మకుటేన విరాజిత లలాటపట్ట సంభ్రాజతే సంలగ్నతిలకాంచిత రాజీవాయతనేత్రాంత నీలోత్పలదలేక్షణ సంతప్త హేమ ఖచిత ఆడంగాభరణాన్విత ఆంబూలచర్వనరత రక్తజిహ్వా విరాజిత పతాకాభరణోపేత ముక్తాహారోపశోభిత స్వర్ణకంకణ సంయుక్తైర్బాహుభిర్యుత సువర్ణరత్న ఖచిత కాంచీదామ విరాజిత కదలీలలితస్తంభ సన్నిభోరుయుగాన్విత శ్రియా విరాజిత పదా
भक्तत्राणपरायणा भक्तत्राणपरायणा अन्योन्याश्लिष्टहृद्बाहू अन्यान्याश्लिष्टहृद्बाहो गौरी शङ्करसंज्ञकम् सनातनं परं ब्रह्म सनातनं परं ब्रह्म परमात्मानमव्ययम् आवाहयामि जगता ईश्वरं ईश्वरं परमेश्वरं मङ्गलायतनं देवम् मङ्गलायतनं देवं युवानमतिसुन्दरम् ध्यायेत् कल्पतरोर्मूले कल्पतरो मूले सुखासीनं सहोमया सुखासीनं सहमया आगच्छ गच्छ भगवन् गच्छ गच्छ भगवन् देवेश परमेश्वर देवेश परमेश्वर सच्चिदानन्दभूतेश सच्चिदानन्दभूतेश पार्वतीश नमोऽस्तु ते पार्वतीश नमोऽस्तु ते रुद्रो नर उमा नारी रुद्रो नर उमा नारी तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रो ब्रह्मा उमावाणी रुद्रो ब्रह्मा उमावाणी तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रो विष्णुमालक्ष्मीः विष्णुर्मालक्ष्मीः तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रः सूर्य उमा छाया रुद्रसूर्य उमा छाया तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रः सोम उमा तारा रुद्रसोम उमा तारा तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रो दिवा उमा रात्रिः रुद्रो दिवा उमा रात्रिः तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रो यज्ञ उमा वेदिः रुद्रो यज्ञ उमा वेदिः तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रो वह्निरुमा स्वाहा रुद्रो वह्नि उमा स्वाहा तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रो वेद उमा शास्त्रम् रुद्रो वेद उमा शास्त्रम् तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रो वृक्ष उमा वल्ली रुद्रो वृक्ष उमा वह्नि तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रो गन्ध उमा पुष्पम् रुद्रो गन्ध उमा पुष्पम् तस्मै तस्यै नमो नमः तस्मै तस्यै नमो नमः रुद्रो लिङ्ग उमा पीठम् रुद्रो लिङ्ग उमा पीठम् तस्मै तस्यै नमो नमः तस्मै तस्यै नमः यस्वचेतश्वेतेरश्मि सह केतुमद्भिः माताजिदैर्बलवद्भ्यजवीराजाय महव्याय शर्वो यजामहे सुगन्धिं वट्टिवर्धनम् र्मुष्येयमामृतात् गौरी विमाय सलिलानि दक्षस्येन वदीद्युपदीपदी नवपदी बभूवि सहस्र कर परमेभ्यो नमस्ते रुद्रमन्यवतो दिषभे नमः नमस्ते स्तधन्वने बाहुभ्यामुदते नमः ॐ ह्रीं नमः शिवाय सद्यो जातं प्रपद्यामि भूर्भुवस्सर्वमस्मिन् कुम्भेऽस्यां रजतप्रतिमायां धीदेवी समेत महादेवरुद्रं ध्यायामि आवाहयामि अस्मिन् कुम्भेऽस्यां प्रतिमायां
रजतप्रतिमायां दृक्तिदेवी समेत शिवरुद्रं ध्यायामि आवाहयामि भूर्भुवस्सर्वमस्मिन् कुण्डे अस्यां प्रतिमायां रजतप्रतिमायां उशनादेवी समेत रुद्रं ध्यायामि आवाहयामि अस्मिन् कुण्डे अस्यां प्रतिमायां रजतप्रतिमायां उमादेवी समेत शङ्कररुद्रं ध्यायामि आवाहयामि अस्मिन् कुण्डे अस्यां प्रतिमायां रजतप्रतिमायां नियुक्देवी समेत नीललोहितरुद्रं ध्यायामि आवाहयामि अस्मिन् कुण्डे अस्यां प्रतिमायां रजतप्रतिमायां सप्तदेवी समेत ईशानरुद्रं ध्यायामि आवाहयामि अस्मिन् कुण्डे अस्यां रजतप्रतिमायां इलादेवी समेत विजयरुद्रं ध्यायामि आवाहयामि अस्यां रजतप्रतिमायां अंबिकादेवी समेत भीमरुद्रं ध्यायामि आवाहयामि अस्यां रजतप्रतिमायां इरावती समेत देवदेवरुद्रं ध्यायामि आवाहयामि अस्मिन् कुण्डे अस्यां रजतप्रतिमायां शुद्धादेवी समेत भवोद्भवरुद्रं ध्यायामि आवाहयामि अस्मिन् कुण्डे अस्यां रजतप्रतिमायां प्रधानकलशे दीक्षादेवी समेत आदित्यात्मकश्रीरुद्रं ध्यायामि आवाहयामि उपकुम्भे सपरिवारं सोमास्कन्दपरमेश्वरं ध्यायामि आवाहयामि आवाहितानां महाभागादीनां प्राणप्रतिष्ठामहानन्दस्य सुखं चिरं दुःखं स्वाहा सान्निध्यं कुर्वन्तु स्वाहा सोनी देवनारस्मादुत्पत्नप्राणविघ्नोः धेग्भोगं चोत्पश्येम सूर्यमुत्करन्दमनमदे मलयाः न स्वस्ति यत्भागसंस्कारात्मं कुर्यात् ॐ प्राणभक्ति नमः या दयेः प्राणामृतमाव प्राणानेदगथा स्थानमुपह्वजते ॐ यादगिरस्य परमाशिवमभवते नमः राजनव्याजातपदयानार्दनमय ॐ ह्रीं नमः शिवाय सद्यो जाताय वै नमो नमः रत्नसिंहासनं समर्पयामि रातेर्दशिवातनोर्घातापापकाशिनी ज्ञानस्तरवादन्तमया गिरिशन्ताभिजागरीः ॐ ह्रीं नमः शिवाय भवे भवेनाधिभवे भवस्व पादयोपाद्यं समर्पयामि कामिषङ्गिरिशन्दहस्ते बिभर्गस्तवे स्वाङ्गिरिप्रदाङ्गुरमाहिनं जगते ॐ ह्रीं नमः शिवाय भवोद्भवाय नमः अर्घ्यं समर्पयामि शिवेन वचसा गिरिधाच्च वदामसि सर्वविद्यगतयक्षगं समनासते ॐ ह्रीं नमः शिवाय वामदेवाय नमः आचमनीयं समर्पयामि अध्यवाचतिभक्तापसमादेत्याभिजगे अहेगिस्तदर्भान्यं भयं सर्वास्यादधान्यः ॐ ह्रीं नमः शिवाय ज्येष्ठाय नमः मधुपर्कं समर्पयामि मंगलः ये देवाः ॐ ह्रीं नमः शिवाय श्रेष्ठाय नमः शुद्धोदकस्नानं समर्पयामि आचमनीयं समर्पयामि असोम्यो वसत्पनीलग्रीवोहितः तेनं गोपामदृशन्नदृहत्यः तेनं विश्वाभवदानुदर्कामणयादनः ॐ ह्रीं नमः शिवाय रुद्राय नमः वस्त्रोत्तरीयं समर्पयामि नमोस्तरीलग्रीवैदुधेताभ्याजमेधये नमः ॐ ह्रीं नमः शिवाय कालाय नमः समर्पयामि ॐ ह्रीं नमः कालविकरणाय नमः गन्धाक्षदान् समर्पयामि नमः शिवाय कालविकरणाय नमः समालां समर्पयामि पूजयामि ॐ भवाय देवाय नमः ॐ शताय देवाय नमः ॐ ईशानाय देवाय नमः ॐ पशुपतये देवाय नमः ॐ रुद्राय देवाय नमः ॐ रुद्राय देवाय नमः ॐ
ॐ भीमाय देवाय नमः ॐ महते देवाय नमः ॐ भवस्य देवस्य पत्नी नमः ॐ सर्वस्य देवस्य पत्नी नमः ॐ ईशानस्य देवस्य पत्नी नमः ॐ वशपतेः देवस्य पत्नी नमः ॐ रुद्रस्य देवस्य पत्नी नमः ॐ उग्रस्य देवस्य पत्नी नमः ॐ भीमस्य देवस्य पत्नी नमः ॐ महतो देवस्य पत्नी नमः ॐ महादेवाय नमः ॐ शिवाय नमः ॐ रुद्राय नमः ॐ शङ्कराय नमः ॐ नीललोहिताय नमः ॐ ईशानाय नमः ॐ विजयाय नमः ॐ भीमाय नमः ॐ देवदेवाय नमः ॐ भवोद्भवाय नमः ॐ दीक्षादेवी समेत आदित्यात्मक श्रीरुद्राय नानाविधपरिमलपत्रपुष्पाणि समर्पयामि धूपम् स्वपत्तिनो विसर्जयामि ॐ नमः शिवाय बलाय नमः